अथ द्वादशोऽध्यायः। ध्यानम्। विद्योद्दामसमप्रभां मृगपते स्कन्धस्थितां भीषणां कन्याभिकरवालखेटविलसद्हस्ताभिरासेवितां हस्तैश्चक्रगदाशिखेटविशिखां चापं गुडं तर्जनीं बिभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। देव्युवाच एभिः स्तवैश्च मां नित्यं स्तोष्यते यः समाहितः तस्याहं सकलां बाधां नाशयिष्यामि संशयं। मधुकैटभनाशं च महिषासुरघातनं कीर्तयिष्यन्ति ये तद्वद्वधं शुम्भनिशुम्भयोः। अष्टम्यां च चतुर्दश्यां नवम्यां चैकचेतसः श्रोष्यन्ति चैव ये भक्त्या मम माहात्म्यमुत्तमं। न तेषां दुष्कृतं किञ्चित् दुष्कृतोत्थानचापदः भविष्यति न दारिद्र्यं न चैवेष्टवियोजनं। शत्रुतो न भयं तस्य दस्युतो वा न राजतः न शस्त्रा न लतो योगात् कदाचित् सम्भविष्यति। तस्मान्मैतन्माहात्म्यं पठितव्यं समाहितैः श्रोतव्यं च सदा भक्त्या परं स्वस्तयनं हि तत्। उपसर्गान् शेषांस्तो महामारी समुद्भवान् तथा त्रिबुधमुत्पातं माहात्म्यं समयेन मम। यत्रैतत्पठ्यते सम्यक् नित्यमायतने मम सदा न तद्विमोक्ष्यामि सन्निधं तत्र मे स्थितं। बलिप्रदाने पूजायामग्निकार्ये महोत्सवे सर्वं ममैतच्चरितम् उच्चार्यं श्राव्यमेव च। जानता जानता वापि बलिपूजां तथा कृतं प्रतीक्षिष्याम्यहं प्रीत्या वह्निहोमं तथा कृतं। शरत्काले महापूजा क्रियते या च वार्षिकी तस्यां ममैतन्माहात्म्यं श्रुत्वा भक्तिसमन्वितः सर्वा बाधा विनिर्मुक्तो धनधान्यसुतान्वितः। मनुष्यो मत्प्रसादेन भविष्यति न संशयः श्रुत्वा ममैतन्माहात्म्यं न चोत्पत्तयः शुभाः। पराक्रमं च युद्धेषु जायते निर्भयः पुमान् रिपवः संशयं यान्ति कल्याणं चोपपद्यते। नन्दते च कुलां पुंसां माहात्म्यं मम शृण्वतां शान्तिकर्मणि सर्वत्र तथा दुःस्वप्नदर्शने। ग्रहपीडासु चोग्रासु माहात्म्यं शृणुयान् मम उपसर्गाः समं यान्ति ग्रहपीडाश्च दारुणाः। तो स्वप्नं च निभिर्दृष्टं सुस्वप्नमुपजायते बालग्रहा विभूतानां बालानां शान्तिकारकं। सङ्घातभेदे चरिणां मैत्रीकरणमुत्तमं दुर्वृत्तानां शेषाणां बलहानिकरं परं। रक्षोभूतपिशाचानां पठनादेव नाशनम्। सर्वं ममैतन्माहात्म्यं मम सन्निधिकारकं पशुपुष्पार्घधूपैश्च गन्धदीपैस्तथोत्तमैः विप्राणां भोजनैर्होमैः प्रोक्षणीयैर्हर्निशम् अन्यैश्च विविधैर्भोगैः प्रदानैर्वत्सरेण या प्रीतिर्मे क्रियते सास्मिन् सकृत्सुचरिते श्रुते। श्रुतं हरति पापानि तथा रोग्यं प्रयक्षति रक्षां करोतु भूतेभ्यो जन्मनां कीर्तनं मम। युद्धेषु चरितं यन्मे दुष्टदैत्यनिवर्हणं तस्मिन् श्रुते वैरकृतं भयं पुंसां न जायते। युष्माभिस्तुतयो याश्च ब्रह्मर्षिभिः कृताः ब्रह्मणा च कृतास्तास्तु प्रयक्षन्ति शुभां मतिम्। अरण्ये प्रान्तरे वापि दावाग्निर्परिवारितः दस्युभिर्वावृतः शून्ये गृहीतो वापि शत्रुभिः। सिंहव्याघ्रानुयातो वा वने वा वनहस्तिभिः राज्ञा क्रुद्धेन चाज्ञाप्तो बध्यो बन्धगतोऽपि वा आघूर्णितो ववातेन स्थितः पोते महार्णवे। पतस्तु चापि शस्त्रेषु संग्रामे भृशदारुणे सर्वा बाधासु घोरासु वेदनाभ्यर्थितोऽपि वा। स्मरन् ममैतच्चरितं नरो मुच्येत सङ्कटात् मम प्रभावात् सिंहाद्या तस्य वो वैरिणस्तथा दूरादेव पलायन्ते स्मरतश्चरितं मम। ऋषिरुवाच इत्युक्ता स भगवती चण्डिका चण्डविक्रमा पश्यत्यामेव देवानां तन्त्रैवान्तरधीयतः तेऽपि देवा निरातङ्काः स्वाधिकारान्यथा पुरा। यज्ञभागभुजः सर्वे चक्रुर्विनिहतारयः दैत्याश्च देव्या निहते शुम्भे देवरिपौ युधि जगद्विधिंसिनि तस्मिन् महोग्रे तुलविक्रमे। नुशुम्भे च महावीर्ये शेषाः पातालमाययुः। एवं भगवती देवी सा नित्यापि पुनः पुनः सम्भूय कुरुते भूप जगतः परिपालनं। ते तन्मोह्यते विश्वं सैव विश्वं प्रसूयते सा याचिता च विज्ञानं तुष्टा रिद्धिं प्रयक्षति। व्याप्तं तयेतत्सकलं ब्रह्माण्डं मनुजेश्वरं महाकाल्या महाकाले महामारी स्वरूपया सैव काले महामारी सैव सृष्टिर्भवत्यजा।
स्थितिं करोतु भूतानां सैव काले सनातनी भवकाले नृणां सैव लक्ष्मीर्विद्धिप्रदाग्रही सैवाभावे तथा लक्ष्मीर्विनाशनोपजायते तथा सम्पूजिता पुष्पैर्धूपगन्धादिभिस्तथा ददापि वित्तं पुत्रांश्च मतिं धर्मे गतिं शुभां श्रीमार्कण्डेयपुराणे सामर्णिके मन्वन्तरे देवी माहात्म्ये फलस्तुतिर्नाम द्वादशो पुष्पः श्रीजगदम्बार्पणमस्तु।